ॐ स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोश्रित्वा प्रणमामि मुहुर्मुहुः। नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। हरि ओम। श्रूयते? आं श्रूयते महोदय। कथमस्ति भगिनी? सम्यक् अस्मि। भवान् कथमस्ति महोदय? अहमपि अस्मि, चलति। अन्ये कुत्र गतम्? न जानामि महोदय। केवलं भवती एव आगतवती अस्ति। मंगलवासरे वर्गं कृतवती भवती? न महोदय। न कृतवती? न। ओ। कृतवती महोदय। पूर्वस्मिन् वर्गे मंगलवासरे कृतवती। मम पूर्वस्मिन् पर्याये यः वर्गः आसीत् तं वर्गं भवती कृतवती? न महोदय। एकं वर्गं भवती न कृतवती खलु? आम्। अस्तु। वयम् एकां कथां पठामः स्म खलु? आम् महोदय। अद्यापि पूर्वस्मिन् वर्गे तु भवती नासीत् खलु? न महोदय। अतः स्क्रीन् दृश्यते।
जानाति खलु अस्माभिः एका कथा पठ्यते स्म। कथायाः नाम किमासीत्? सुखदः नववत्सरः इति आसीत् खलु? श्रूयते? आम् आम् सुखदः नववत्सरः इत्याख्याम् एकां कथां वयं पठामः स्म। तस्यां कथायाम् अस्माभिः किं दृष्टं? कश्चित् नायकः आसीत्। नायकस्य नाम आसीत् उमेशः। तस्य उमेशस्य पत्नी गृहे नास्ति, श्वशुरालये न तिष्ठति। सा स्वस्य मातृगृहे तिष्ठति। इदानीम् उमेशस्य या भातृजाया अस्ति सापि उमेशस्य तथा परिचयं न करोति। खिन्नः अस्ति उमेशः। एवं खिन्नः सा वदति, सा चिन्तयति कथं तस्य पत्नी स्वस्य श्वशुरगृहं परित्यज्य स्वमातृगृहं गतवती अस्ति इति चिन्तयति। कः? उमेशः चिन्तयति। एका कथा आगता अस्ति यत् उमेशस्य पत्नी आसीत्। पत्न्याः नाम आसीत् पार्वती। सा पार्वती अति सरला, अतीव नाम कोमला च आसीत्। नाम वस्तुतस्तु तस्य वर्तमानस्य ज्ञानं किमपि नासीत्, अतः सा आधुनिकी नासीत्। इत्यतः तस्याः या श्वश्रुः सासुडी सा किं कृतवती अस्ति? संस्कृतः न श्रूयते महोदय। स्पष्टं न श्रूयते वा? न। हरि ओम्। आं श्रूयते इदानीम्। किं भवति न जाने। श्रूयते खलु? हरि ओम्। आं श्रूयते। न उमेशस्य पत्नी इदानीं श्वशुरगृहे नास्ति। कथं नास्ति? तां कथाम् अत्र उपस्थापयति उमेशः। इदानीम् इतः पठामः। कदा इत्यर्थः किमस्ति? यदा जनन्याः पुरतः कदाचित् पत्न्याः पादतः सुतायाश्च न श्रूयते महोदय। न श्रूयते? मम तु नेट्वर्क् बहु सम्यक् अस्ति भोः। इदानीं श्रूयते? आम्। यदा जनन्याः पुरतः उमेशः कदाचित् पत्न्या पार्वत्याः सुतायाः सुदीपायाश्च आनयनचर्चां प्रावर्तयत्, तदा तस्य जननी स्वकीयेन उत्तरदायित्वेन आत्मानं मुक्तां प्रदर्शयन्ती अकथयत्, तव एव सम्पूर्णः दोषः आसीत्। त्वं पत्नीम् अनुकूलां कर्तुं न प्राभवः। तस्मादेव तस्याः जनकः अस्मद् गृहं समागत्य अस्माकं सर्वेषाम् अपमाननं कर्तुं समर्थः बभूव। इत्येवं जनन्याः
वाक्यानां समाकरणात् उमेशस्य मानसे क्रोधः एव अवर्तत। सा अचिन्तयत् यत् अहं मूकदर्शकः भूत्वा पत्न्याः विषये सर्वथा अनुचितं व्यवहारमेव करोमि। एकवारं पठतु सुपर्णा भगिनी। तस्य पत्नी पार्वती प्रायः 7 वर्षेभ्यः पूर्वं श्वशुरालयं परित्यज्य मातृगृहं इतः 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 अहं कुतः पठामि इतः पार्वती केवलं वर्षत्रयमेव तेन सार्धं निवासं कृतवती आसीत्। यदा तस्य जनकः श्रूयते वा? किं महोदय? इतः पठतु। इतः पाठितवान् खलु अहं। किं महोदय? पठते वा? न श्रूयते महोदय। किमपि न श्रूयते महोदय। न श्रूयते। शब्दस्य कर्तनं भवति। हरि ओम्। जानोति? हरि ओम्। आं महोदय। भवति वा इदानीमपि? इदानीं तु न भवति। उच्यते? इदानीं भवति। पुनः श्रूयते वा? आम्। इदानीं न श्रूयते। महोदय शब्दस्य कर्तनं भवति भोः।
हरि ओम् इदानीं श्रूयते? आं श्रूयते। अस्तु। न जाने ममैव समस्या भवति। दृश्यते खलु? दृश्यते। इतः पठतु सुपर्णौ। यदा जनन्याः इति इत्यर्थः। जनन्याः पुरतः उमेशः कदाचित् पत्न्याः पार्वत्याः सुतायाः सुदीपायाश्च आनयन चर्चां प्रावर्तयेत्। तदा तस्य जननी स्पष्टतया प्रावर्तयत्। किं महोदय न श्रूयते? प्रावर्तयत्। तदा तस्य जननी स्पष्टतया स्वीयेन उत्तरदायित्वेन आत्मानं मुक्तं प्रदर्शयन्ती अकथयत्, तव एव सम्पूर्णदोषः आसीत्। त्वं पत्नीम् अनुकूलां कर्तुं न प्राभवः। तस्मादेव तस्याः जनकः अस्मात् किं लिखितमस्ति महोदय? अस्मद् गृहं समागत्य अस्माकं सर्वेषाम् अपमाननं कर्तुं समर्थः बभूव। इत्येवं जनन्याः वाक्यानां समाकर्णनात् उमेशस्य मानसे क्रोधः एव प्रावर्तत। सः अचिन्तयत् यत् अहं मूकदर्शको भूत्वा पत्न्याः विषये सर्वथा अनुचितं व्यवहारमेव अनुष्ठितवान् इति। पार्वती केवलं वर्षत्रयमेव तेन सार्धं निवासं कृतवती आसीत्। यदा तस्याः जनकः समागत्य तां स्वगृहं नीतवान्, तदानीं तस्याः पुत्री सुदीपा एकवर्षदेशीया एव बभूव। तयोः गमनस्य अनन्तरं अस्तु। एतत् परं वयं पठामः। एतावत् अस्य अर्थं वयं जानीमः। किमस्ति? यदा जनन्याः पुरतः उमेशः कदाचित् पत्न्याः पार्वत्याः सुतायाः सुदीपायाश्च आनयनचर्चां प्रावर्तयत्, तदा तस्य जननी स्पष्टतया स्वीयेन उत्तरदायित्वेन आत्मानं मुक्तां प्रदर्शयन्ती अकथयत्। यदा जनन्याः पुरतः उमेशः कदाचित् अर्थात तस्य पत्नी शुश्रालयं परित्यज्य स्वमातृगृहं गतवती अस्ति। तत्र पूर्णतया प्रायः अधिकाधिकं दोषाः उमेशस्य गृहे गृहस्थानाम् एव आसन्, परन्तु तथापि उमेशस्य गृहस्थाः ताम् आनेतुं कदापि प्रयत्नं न कृतवन्तः। परन्तु यतः उमेशः कदापि पितुः उपरि वक्तुं न शक्नोति स्म इति कारणात् यदा कदाचित् तस्याः पतिः अत्याचारी भवति चेदपि न श्रूयते महोदय, शब्दस्य कर्तनं भवति। स्पष्टतया न श्रूयते महोदय। न श्रूयते वा?
कस्य कारणम् इति तु अहं न जानामि। जयश्री भगिनी इदानीं भवती श्रूयते। शृणोति वा? इदानीं श्रूयते। मध्ये मध्ये वर्तते वा? मम तु नेट्वर्क् स्पीड् बहु सम्यक् अस्ति, परन्तु अहं न जानामि कथं भवति एवम्। श्रूयते खलु? आम् श्रूयते। तर्हि इदानीं सः कदाचित् उमेशः कदाचित् किम् उक्तवान्, जनन्याः पुरतः उमेशः कदाचित् पत्न्याः पार्वत्याः सुतायाः सुदीपायाश्च आनयनचर्चां प्रावर्तयत्। कः प्रावर्तयत्? उमेशः प्रावर्तयत्। किं प्रावर्तयत्? प्रावर्तयत्। कस्याः पुरतः प्रावर्तयत्? जनन्याः पुरतः प्रावर्तयत्। जनन्याः पुरतः। अर्थः स्पष्टः अस्ति, प्रावर्तयत् एतावत्। যখন উমেশ তার স্ত্রী পার্বতীকে এবং কন্যা সুদীপাকে আনা কিছু কথা বলতো, তদা তস্য জননী স্পষ্টতয়া স্বীয়েন উত্তরদায়িত্বেন আত্মা মুক্তাং প্রদর্শয়ন্তি অকথয়त्। का अकथयत्? हरि ओम्, श्रूयते खलु? तस्य जननी स्पष्टतया स्वीयेन उत्तरदायित्वेन उमेशस्य जननी अकथयत्। जननी अकथयत्। कीदृशी जननी? आत्मानं मुक्तां प्रदर्शयन्ती जननी। आत्मानं मुक्तां प्रदर्शयन्ती जननी। कस्मात् आत्मानं मुक्तां प्रदर्शयन्ती? स्वेन उत्तरदायित्वेन आत्मानं मुक्तां प्रदर्शयन्ति। जननी अकथयत्। अर्थः स्पष्ट अस्ति? अर्थात् स्वस्य यद् उत्तरदायित्वं भवति, अहं गृहस्य कर्ता, यः गृहस्य कर्ता भवति तस्य बहु किमपि उत्तरदायित्वं भवति, परन्तु तस्य माता सर्वमपि उत्तरदायित्वं परित्यज्य किं स्पष्टतया उक्तवती? किम् उक्तवती? तव एव सम्पूर्णः दोषः आसीत्। त्वं पत्नीम् अनुकूलां कर्तुं न प्राभवः। तस्मादेव तस्याः जनकः अस्मद्गृहं समागत्य अस्माकं सर्वेषाम् अपमाननं कर्तुं समर्थः बभूव इत्येवम्। तव एव सम्पूर्णः दोषः आसीत्। कः आसीत्? दोषः आसीत्। दोषः आसीत्। कस्य दोषः आसीत्? सम्पूर्णः कस्य? उमेशस्य दोषः आसीत्। एव सम्पूर्णः दोषः इति का वदति? उमेशस्य जननी वदति। त्वं पत्नीम् अनुकूलां कर्तुं न प्राभवः। त्वं पत्नीम् अनुकूलां कर्तुं न प्राभवः। त्वं नाम अत्र त्वं कः? उमेशः। पत्नी स्व अनुकूलां
अनुकूलयितुं न प्राभवः न शक्नोः न शक्तवान् भवान् न समर्थः हम स्वयं पत्नीम् अनुकूलयितुं समर्थः अस्ति प्राभवः इत्यत्र धातुः अस्ति किं महोदय स्पष्टरूपेण न श्रूयते। प्राभवः इत्यत्र कः धातुः भू धातुः अस्ति। भू धातुः अस्ति। कः उपसर्गः प्रा उपसर्ग। प्रा इति उपसर्ग अस्ति। प्रा इति उपसर्गः अस्ति खलु। प्रा इति उपसर्गः अस्ति। अस्तु, कः लकारः अस्ति लङ् लकारः अस्ति। लङ् लकारः। प्राभवः रूपाणि वक्तुं शक्नोति महोदय रूपाणि वक्तुं शक्नोति न श्रूयते, सम्यक् रूपेण न श्रूयते। इदानीमपि न श्रूयते वा? श्रूयते परन्तु स्पष्टरूपेण न श्रूयते। आम् महोदय। तस्मादेव तस्याः जनकः अस्मद् गृहं समागत्य अस्माकं सर्वेषाम् अपमाननं कर्तुं समर्थः बभूव। तस्मादेव कस्याः जनकः? तस्याः जनकः नाम कस्याः जनकः? पार्वत्याः जनकः। पार्वत्याः जनकः अस्मद् गृहं समागत्य अस्माकं सर्वेषाम् अपमाननं कर्तुं समर्थः बभूव। कथं समर्थः बभूव इति वक्तुं शक्नोति वा? कथं अपमाननं कर्तुं समर्थः बभूव? पर अपमान করতে সমর্থ হয়েছিল বলে উমেশের নামে করে। इति वाक्येन वक्तुं शक्नोति वा? हरि ओम्। उमेशस्य पार्वत्य जनकः মানে উগ্র আর মানে রাগী স্বভাবের ছিল, সেই জন্য अत्रैव कारणं खलु। কি মহোদয়? उमेशस्य जननी किं चिन्तयति? यत् उमेशः स्वपत्नीं अनुकूलं कर्तुं न प्रभवः।
न प्राभव अत्र उमेशः इति अस्ति अतः न प्राभवत् इति कारणात् पार्वत्याः जनकः उमेशस्य गृहं समगत्य तत्परिवारस्थानां सर्वेषाम् अपमाननं कर्तुं समर्थः बभूव। अर्थः स्पष्टः अस्ति? हाँ महोदय। जनन्याः वाक्यानां समाकरणात् उमेशस्य मानसे क्रोधः एव प्रावर्तत। कः प्रावर्तत? क्रोधः प्रावर्तत। क्रोधः एव प्रावर्तत। कुत्र क्रोधः? तस्य मानसे क्रोधः एव प्रावर्तत। उमेशस्य मानसे क्रोधः एव प्रावर्तत। किं श्रुत्वा उमेशस्य मानसे क्रोधः प्रावर्तत? जनन्या वाक्यानां श्रुत्वा वाक्यं श्रुत्वा वाक्यानि श्रुत्वा उमेशस्य मानसे क्रोधः एव प्रावर्तत। सः अचिन्तयत्। कः अचिन्तयत्? उमेशः अचिन्तयत्। यत् अहं मूकदर्शकः भूत्वा पत्न्याः विषये सर्वथा अनुचितं व्यवहारमेव अनुष्ठितवान्। अहं नाम कः? अहं कः अत्र? अहं उमेशः। अहं कः? उमेशः। अहं मूकदर्शकः भूत्वा कीदृशः भूत्वा? मूकदर्शकः भूत्वा पत्न्याः विषये। कस्य विषये? पत्न्याः विषये। पत्न्याः नाम पार्वती। पार्वती पार्वती। तस्याः पत्न्याः नाम पार्वती। पार्वत्याः विषये सर्वदा अनुचितं व्यवहारमेव अनुष्ठितवान्। कीदृशं व्यवहारम् अनुष्ठितवान्? अनुचितं व्यवहारम् एव अनुष्ठितवान्। उमेशः अनुचितं व्यवहारमेव अनुष्ठितवान् इति। पार्वती केवलं वर्षत्रयमेव तेन सार्धं निवासं कृतवती आसीत्। यदा तस्याः जनकः समागत्य तां स्वगृहं नीतवान् तदानीं महोदय स्पष्टरूपेण न श्रूयते। न श्रूयते। श्रूयते परन्तु स्पष्टरूपेण न श्रूयते। इदानीमपि न श्रूयते। श्रूयते वा? आं श्रूयते। आं महोदय श्रूयते। श्रूयते महोदय।
इदानीं श्रूयते? आं महोदय श्रूयते। अस्तु। पार्वती केवलं वर्षत्रयमेव तेन सार्धं निवासं कृतवती आसीत्। यदा तस्याः जनकः समागत्य तां स्वगृहं नीतवान् तदानीं तस्याः पुत्री सुदीपा एकवर्षदेशीया एव बभूव। तयोः गमनस्य अनन्तरं 7 वर्षाणि व्यतीतानि। एतेषु वर्षेषु कश्चिदपि तौ न स्मरति स्म, परन्तु दुरभिमानम् अहङ्कारं वा अनुचिन्त्य सम्बन्धानां पुनः स्थापनविषये ताभ्यां किमपि चिन्तनं नैव कृतम्। रमेशस्य वैवाहिकं जीवनम् अग्रे कथं चलेत् किं वा भवेत् इति न ध्यातम्। अथ च एतत् सम्बन्धविनाशविषये तयोः मनसि अल्पं दुःखमपि न प्रतीयते स्म। उमेशस्तु पत्नी पुत्र्यौ कदापि न व्यस्मरत्। तयोः गमनस्य अनन्तरं गहनम् एकाकित्वं तं दंष्टुमेव धावति स्म, परन्तु पारवश्यात् सः सर्वं विस्मृतवान् इव व्यवहरति स्म। पठतु एकवारं। जयश्री भगिनी। आं महोदय। पार्वती केवलं वर्षत्रयमेव तेन सार्धं निवासं कृतवती आसीत्। यदा तस्याः जनकः स्वमागत्य तां स्वगृहं नीतवान् तदानीं तस्याः पुत्री सुदीपा एकवर्षदेशीया एव बभूव। तयोः गमनस्य अनन्तरं 7 वर्षाणि व्यतीतानि। एतेषु वर्षेषु कश्चिदपि तौ न स्मरति स्म, यद्यपि तस्य जनकस्य कदाचित् तयोः चर्चां विदधतः स्म, परन्तु दुरभिमानम् अहङ्कारं वा अनुचिन्त्य सम्बन्धानां पुनः स्थापनविषये ताभ्यां किमपि चिन्तनं नैव कृतम्। रमेशस्य वैवाहिकं जीवनम् अग्रे कथं चलेत् किं वा भवेत् इति न ध्यातम्। अथ च एतत् सम्बन्धविनाशविषये तयोः मनसि अल्पं दुःखमपि न प्रतीयते स्म। उमेशस्तु पत्नी पुत्र्यौ कदापि न व्यस्मरत्। तयोः गमनस्य अनन्तरं गहनम् एकाकित्वं तं द्रष्टुमेव धावति स्म। सुदीपायाः स्मृतिस्तु तस्य मानसपटले निरन्तरमेव स्पन्द्यते स्म, परन्तु
सन्ध्योतते स्म। सन्ध्योतते स्म। परन्तु पारवस्यात् सः सर्वं विस्मृतवान् इव व्यवहरति स्म। व्यवहरते स्म। व्यवहरति स्म। किं वदति? पार्वती केवलं वर्षत्रयमेव तेन सार्धं निवासं कृतवती आसीत्। किं कृतवती? निवासं कृतवती। निवासं कृतवती। कया सह अथवा केन सह? रमेशेन सह। सः पार्वती वर्षत्रयमेव निवासं कृतवती। पार्वती कति वर्षं यावत् निवासं कृतवती? कति वर्षाणि यावत्? पार्वती वर्षत्रयम् एव निवासं कृतवती। वर्षत्रयं यावदेव निवासं कृतवती, अर्थात् तेषां विवाहः 3 वर्षं यावत् अभवत्। यदा तस्याः जनकः समागत्य तां स्वगृहं नीतवान् तदानीं तस्याः पुत्री सुदीपा 1 वर्षदेशीया एव बभूव। तर्हि सुदीपायाः वयः कियदासीत्? 1 वर्षदेशीया बभूव। 1 वर्षदेशीया सा आसीत्। सा तस्य उमेशस्य सुतायाः नाम किम् आसीत्? सुदीपा आसीत्। सुदीपा। तयोः गमनस्य अनन्तरं 7 वर्षाणि व्यतीतानि। कति वर्षाणि व्यतीतानि? 7 वर्षाणि व्यतीतानि। तयोः कयोः गमनस्य अनन्तरं? पार्वती सुदीपयोः। पार्वती सुदीपाश्च। पार्वती सुदीपयोः। सम्यगेव उक्तवती आसीत् खलु भवती? पार्वती सुदीपयोश्च अथवा पार्वत्याः सुदीपायाश्च। एतेषु वर्षेषु कश्चिदपि तौ न स्मरति स्म। कौ न स्मरति स्म? पार्वती सुदीपाश्च। तौ न स्मरति स्म। पार्वतीं सुदीपाञ्च। अत्र तौ भवति वा? ते भवति। ते भवति खलु। कश्चिदपि ते न स्मरति स्म। योई तादेर दुजनके मने करतो ना। यद्यपि तस्य जननी जनकश्च कदाचित् तयोः चर्चां विदधतः स्म, परन्तु दुरभिमानम् अहङ्कारं वा अनुचिन्त्य सम्बन्धानां पुनःस्थापन विषये ताभ्यां किमपि चिन्तनं नैव कृतम्। यद्यपि तस्य जननी जनकश्च, कस्य जननी जनकश्च? उमेशस्य जननी जनकश्च। उमेशस्य जननी जनकश्च कदाचित् कखनो कखनो तयोः कयोः पार्वती सुदीपयोः पार्वती सुदीपयोः चर्चां विदधतः स्म, चर्चां कुरुतः स्म, चर्चां विदधतः स्म अथवा चर्चां कुरुतः स्म, परन्तु दुरभिमानम् अहङ्कारं वा अनुचिन्त्य, किम् अनुचिन्त्य? दुरभिमानम् अहङ्कारं वा अनुचिन्त्य सम्बन्धानां पुनःस्थापन विषये ताभ्यां काभ्यां
उमेशस्य जननी जनकाभ्याम् अथवा पार्वती पितृभ्याम् इति वदति चेदेव सर्वं भविष्यति खलु। महोदय पिता च माता च किं भवति? पितरौ पितरौ। तदेव काभ्यां किमपि चिन्तनं नैव कृतं, पितृभ्यां किमपि चिन्तनं नैव कृतं। रमेशस्य वैवाहिकं जीवनम् अग्रे कथं चलेत्, किं वा भवेत् इति न ध्यातम्। अत्र रमेशस्य न भविष्यति, अत्र उमेशस्य भविष्यति। किं भविष्यति? उमेशस्य इति भविष्यति। वैवाहिकं जीवनम् अग्रे कथं चलेत्, किं वा भवेत् इति न ध्यातम्। काभ्यां न ध्यातम्? पितृभ्यां न ध्यातम्। पितृभ्यां न ध्यातम्। अथ च एतत् सम्बन्ध विनाश विषये तयोः मनसि अल्पं दुःखमपि न प्रतीयते स्म। एतत् सम्बन्ध विनाश विषये कस्मिन् विषये? एतत् सम्बन्ध विनाश विषये कयोः मनसि? तयोः नाम पित्रोः मनसि अल्पं दुःखमपि न प्रतीयते स्म। उमेशस्तु पत्नी पुत्र्यै कदापि न व्यस्मरत्। उमेशस्तु पत्नी पुत्र्यौ इति एटा एकसंज्ञा हबे। पत्नी पुत्र्यौ अथवा पत्नीं पुत्रीम् इति भवेत्। तो पत्नी पुत्र्यौ कदापि न व्यस्मरत्। केन व्यस्मरत्? कादेर दुजन के पत्नी के नाम काके काहा काम के काहा केन व्यस्मरत् माने कि कादेर दुजन के भूलते पारेनी। पत्नीं पुत्रीं पत्नीं पुत्रीम् अथवा पत्नी पुत्र्यौ न व्यस्मरत्। का न व्यस्मरत्? तयोः गमनस्य अनन्तरं गहनम् एकाकित्वं तं द्रष्टुमेव धावति स्म। तयोः गमनस्य कयोः गमनस्य? पत्नी पुत्र्योः नद्योः पुत्र्योः पत्नी पुत्र्योः तयोः गमनस्य अनन्तरं गहनम् एकाकित्वं। कीदृशम् एकाकित्वं? गहनम् एकाकित्वं तं द्रष्टुमेव धावति स्म। कं द्रष्टुमेव धावति स्म? मेषं द्रष्टुमेव धावति स्म। मेषं द्रष्टुमेव धावति स्म। अस्ति महोदय। सुदीपायाः स्मृतिस्तु तस्य मानसपटले निरन्तरमेव सन्द्योतते स्म। सुदीपायाः स्मृतिः सुदीपायाः स्मृति सुदीपायाः स्मृति तस्य मानसपटले। कस्य मानसपटले? उमेशस्य मानसपटले निरन्तरमेव सन्द्योतते स्म। किं भवति स्म? निरन्तरमेव सन्द्योतते स्म। परन्तु
पारवश्यात् कस्मात् पारवश्यात् पारवश्यात् सः अर्थात् परवश कारणात् स पराधीनः आसीत् न वा तो हि उमेशः पित्रोः अधीने भवति स्म अतः सः परवशः आसीत् तस्मात् पारवश्यात् सः कः एषः उमेश सर्वं विस्मृतवान् इव व्यवहरति स्म कीदृशं व्यवहरति स्म सर्वं विस्मृतवान् एव सर्वं विस्मृतवान् इव व्यवहरति स्म सर्वं विस्मृतवान् इव व्यवहरति स्म अर्थः स्पष्टः अस्ति आम् कुत्रापि सन्देहः अस्ति वा कथा रोचते आम् रोचते एतस्मिन् सम्पूर्णे सप्तवर्षात्मके काले उमेशः पार्वती च परस्परं सम्पर्कसाधनाय कमपि प्रयासं न कृतवन्तौ एतस्मिन् सम्पूर्णे सप्तवर्षात्मके काले कति वर्षात्मके काले सप्तवर्षात्मके काले सप्तवर्षात्मके काले उमेशः पार्वती च परस्परं संपर्क साधनाय किं साधनाय संपर्क साधनाय किमपि प्रयासं न कृतवन्तौ कमपि प्रयत्नं न कृतवन्तौ कमपि प्रयत्नं वा न कृतवन्तौ उमेशस्य पितुः पार्वत्याः कोऽपि न समागतः कस्य महाप्रयाणकालेऽपि उमेशस्य पितुः महाप्रयाणकाले अपि पार्वत्याः गृहात् कोऽपि न समागतः कस्याः गृहात् पार्वत्याः गृहात् तस्मै न रुचे उमेशाय अपि न रुरुचे हरि ओम् श्रूयते खलु आं महोदय श्रूयते हरि ओम् आं श्रूयते महोदय उमेशाय अपि न रुरुचे कस्मै न रुरुचे उमेशाय अपि न रुरुचे ततस्तु पार्वत्याः पिता अपि षड्भ्यः मासेभ्यः पूर्वमेव दिवङ्गतः कः दिवङ्गतः उमेशस्य पिता उमेशस्य पिता तु दिवङ्गतः तदनन्तरं तस्य श्राद्धादिकर्मणि उमेशस्य श्वशुरगृहात् कोऽपि न तत्र समागतवान् तदनन्तरं किं जातं षड्भ्यः पार्वत्याः पिता अपि कस्याः पिता अपि पार्वत्याः पिता अपि षड्भ्यः मासेभ्यः पूर्वमेव दिवङ्गतः अभवत् कतिभ्यः मासेभ्यः पूर्वं षड्भ्यः मासेभ्यः पूर्वं एव दिवङ्गतः अभूत् अर्थात् दिवङ्गतवान् अर्थः स्पष्टः अस्ति तदानीम् उमेशः श्वशुरालय गमन संकल्पं तु कृतवान् परन्तु
प्राचीन वृत्तान्तजन्य दुःखकारण किमपि विचार्य तं न स्थापितवान् तदानीं निष्ठः कः न श्रूयते महोदय। न श्रूयते। हरि ओम् हरि ओम्। इदानीं श्रूयते। तदानीम् उमेशः कः उमेशः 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 सुरालय गमनसङ्कल्पं तु कृतवान्। गमनसङ्कल्पं कृतवान् उमेशः श्वशुरालयं गमनसङ्कल्पं तु कृतवान्। कृतवान् परन्तु प्राचीन वृत्तान्तजन्य दुःखकारणं अग्रे पादं कथं स्थापितवान् प्राचीन वृत्तान्त दुःखकारणात् किमपि विचार्य अग्रे पदं न स्थापितवान् उमेशः। न श्रूयते महोदय। हरि ओम् श्रूयते। आम् श्रूयते। दृश्यते खलु? दृश्यते। परन्तु प्राचीन वृत्तान्तजन्य दुःखकारणं किमपि विचार्य स्क्रीन् न दृश्यते। प्रेजेण्टिङ्ग् इति दृश्यते केवलम्। हरि ओम् इदानीं दृश्यते। परन्तु प्राचीन दुःखजन्य कारणात् किमपि विचार्य अग्रे पदं न स्थापितवान्। अत्रान्तरे उमेशः ज्ञातवान् यत् पार्वती एकस्मिन् व्यक्ते प्रान्तविधाने लघुवेतनं प्राप्नुवती अध्यापनकार्यं कुर्वती काठिन्येन एव जीवनं यापयति इति। तस्याः कष्टस्य श्रवणात् उमेशस्य हृदये महद् दुःखम् उत्पद्यते स्म। तेन
चिन्त्यते महत् वेतनम् अधिगच्छन् पर्याप्तं धनसमृद्धिभावम् आसाद्यपि अहं शून्य इव वर्ते। मम पत्न्यां संघर्षमयं विषमजीवनं यापयन्त्यां सुतायाञ्च स्वजनन्या सममेव कष्टमयं जीवनं यापयन्त्यां मम धनार्जनेन कस्य वा कः लाभः? मया उभयोः विषयेऽपि अन्यायम् एव समाचरितम्। अतः एषः तूष्णीं भावः निर्वीर्यतां कापुरुषताञ्च द्योतयति। अत्रान्तरे उमेशः ज्ञातवान्। कः ज्ञातवान्? उमेशः ज्ञातवान्। उमेशः ज्ञातवान्। किं ज्ञातवान्? पार्वती एकस्मिन् व्यक्तिगते प्राथमिकविद्यालये लघुवेतनं प्राप्नुवती, अध्यापनकार्यं कुर्वती, काठिन्येन एव जीवनं यापयति इति। कुत्र पाठयति? व्यक्तिगत प्राथमिकविद्यालये। व्यक्तिगते प्राथमिकविद्यालये पाठयति। लघुवेतनं प्राप्नुवती। किं प्राप्नुवती? लघुवेतनं प्राप्नुवती। काठिन्येन एव जीवनं यापयति। काठिन्येन एव जीवनं यापयति। काठिन्येन एव जीवनं यापयति। एकं क्षणम्। हरि ओम। श्रूयते खलु? श्रूयते। काठिन्येन एव जीवनं तस्याः कष्टस्य श्रवणात् उमेशस्य हृदये, कस्य हृदये? उमेशस्य हृदये महत् दुःखम् उत्पद्यते स्म। किम् उत्पद्यते स्म? महत् दुःखम् उत्पद्यते स्म। महत् दुःखम् उत्पद्यते स्म। महोदय कुत्र अस्ति? न श्रूयते। किं महोदय न श्रूयते?
हरि ओम श्रूयते इदानीं? आं महोदय श्रूयते। वृष्टिर्भवति, भवतीनां प्रदेशे वृष्टिर्भवति इदानीं? आं भवति। हम्म, अस्माकमत्र भवति इति कारणात् प्रायः नेट्वर्क् प्राब्लम् भवति अद्य। अहं स्वगृहे जन्माष्टमी पर्वणः शुभाशयाः। न श्रूयते महोदय। न श्रूयते। नेट्वर्क् मम तु स्पीड् दर्शयति भोः, किं भवति न जाने। हरि ओम श्रूयते वा? श्रूयते परन्तु सम्यक् रूपेण न श्रूयते। किं करवाणि? हरि ओम श्रूयते? इदानीं श्रूयते। तर्हि किं उच्यते? तेन चिन्त्यते स्म। केन चिन्त्यते स्म? तेन नाम कथना? उमेशः। उमेशेन। उमेशेन चिन्त्यते स्म। किं चिन्त्यते? महत् वेतनम् अधिगच्छन् पर्याप्तं धनसमृद्धिभावम् आसाद्य अपि अहं शून्ये इव वर्ते। महत् वेतनम् अधिगच्छन् অর্থাৎ আমি প্রচুর টাকা পেয়েও পর্যাপ্তম ধনসমৃদ্ধি ভাবম আসাদ্য পর্যাপ্ত টাকা পয়সা জমিয়েও আমি অহম শূন্যে ইব বর্তে, আমার জীবনটা জিরো হয়ে গেছে, জিরো, এ বিগ জিরো। শূন্যে ইব বর্তে, কিদৃশে বর্তে? शून्ये एव वर्ते। मम पत्न्यां संघर्षमयं विषमजीवनं यापयन्त्यां सुतायञ्च स्वन्यसमेव कष्टमयं यापयन्त्यां मम धनार्जनेन तस्य वा कः लाभः? मम पत्न्यां संघर्षमयं विषमजीवनं यापयन्त्यां, कीदृशं जीवनं यापयन्त्यां? संघर्षमयं जीवनं यापयन्त्यां। संघर्षमयं विषमजीवनं यापयन्त्यां सुतायाञ्च स्वजनन्या सममेव मयं जीवनं यापयन्त्यां कस्याञ्च सुतायां च स्वजनन्या सममेव कष्टमयं जीवनं। स्वजनन्या सममेव कया समं? स्वजनन्या सममेव। स्वजनन्या स्वजनन्या सममेव कष्टमयं जीवनं यापयन्त्यां, कष्टमयं जीवनं यापयन्त्यां, कीदृशं जीवनं यापयन्त्यां? कष्टमयं जीवनं यापयन्त्यां। कष्टमयं जीवनं यापयन्त्यां मम धनार्जनेन कस्य वा कः लाभः? তাহলে আমার স্ত্রী এত কষ্টে আছে, আমার নিজের কন্যা এত কষ্টে আছে, তাহলে আমার এত টাকা অর্জন করে, এত টাকা লাভ করে বা কিসের লাভ? মায়া উভয়োঃ বিষয়ে अपि अन्यायम् एव समाचरितम्।
उभयोः विषये कयोः विषये उभयोः उभयोः विषये विषये उभयोः नाम कयोः पार्वती द्वे सुदीपयोः अच्छा पार्वती सुदीपयोः विषये अपि अन्याय्यम् एव समाचरितम् किं समाचरितम् अन्ययम् एव समाचारितम् अन्यायम् एव समाचारितम् मम एषः तूष्णीं भावः मम निर्वीर्यतां कापुरुषतां च द्योतयति मम तूष्णीं भावः किं द्योतयति मम निर्वीर्यतं कापुरुषतं द्योतयति कापुरुषतां च द्योतयति अर्थात मम बलहीनतायाः कापुरुषतायाः च द्योतनं करोति मम एषः तूष्णीं भावः अर्थः स्पष्टः अस्ति आम् आम् आसाद्य शब्दस्य आसाद्य शब्दस्य किम् अर्थः आसाद्य नाम प्राप्य सादली धातु अस्ति किम् सादली प्राप्तौ सदली सदते सदति आम् इति धातु अस्ति त्याची आसाद नाम प्राप्य प्रवसतु अत्र पश्यतु अस्ति खलु क्षदली विशरणगत्यावसाधनेषु सीदति तस्य कृदन्ते अस्ति आसाद्य तत्र प्रसद्य इति लिखितमस्ति उदाहरणं दत्तमस्ति आसाद्य नाम प्राप्य तर्हि एवं स्वकीयस्य मया उभयोः विषये अपि अन्यायमेव समाचरितम् चिन्त्य पार्वती इदानीं व्यवहारकुशला देशकालज्ञा च वर्तते पार्वती कीदृशी वर्तते इदानीं व्यवहारकुशल देशकालज्ञा च वर्तते भवति पार्वती व्यवहारकुशला देशकालज्ञा च वर्तते आत्मनिर्भरा भूत्वा स्वकीयं जीवनं यापयितुं प्रयत्नः आरब्धः तया कीदृशी भूत्वा आत्मनिर्भरा भूत्वा आत्मनिर्भरा भूत्वा स्वकीयं जीवनं यापयितुं कस्य जीवनं यापयितुं स्वकीयं जीवनं यापयितुं प्रयत्नः आरब्धः तया कया नाम कया पार्वत्या घोरे द्वितीय कष्टे समुद्विग्नता समयेऽपि तया कस्यचिदपि समक्षं सहायतायाचनं न कृतम् घोरे वित्तीय कष्टे कृषि कष्टे वित्तीय कष्टे घोरे वित्तीय कष्टे घोरं नाम भयंकर वित्तीय মানে টাকা বিত্ত ঘোর মানে প্রচুর ঠিক আছে অথবা অনেক
और वित्तीय कष्टे वित्तम न धनम चलो वित्तीय कष्टे समुद्विग्नता समये समुद्विग्नता अस्माकं पार्श्वे कदाचित् धनं न भवति चेत् वयम् उद्विग्नाः भवामः खलु महोदय उद्विग्नाः भवामः तथैव समुद्विग्नता समये अपि कया पार्वत्या पार्वत्या कस्यचिदपि समक्षं सहायता याचनं न कृतम् अर्थात सा कस्यचिदपि साहाय्यं न प्रार्थितवान् बाप रे बाप मेघ डाकছে रे প্রচন্ড মেঘ ডাকছে বাজ প্রচন্ড বিদ্যুৎ চমকাচ্ছে तर्हि अस्ति महोदय श्वशुरालयं परित्यज्य मातृगृहं गता सा सद्यः एव जीवनयापनार्थं कञ्चित् उद्योगम् अन्विष्य यथा कथञ्चित् कार्यव्यापृता सञ्जाता श्वशुरालयं परित्यज्य किं परित्यज्य श्वशुरालयं परित्यज्य मातृगृहं गता सा कुत्र गता सा मातृगृहं गता सा नाम का पार्वती सद्यः एव जीवनयापनार्थं उद्योगमन्विष्य कञ्चित् उद्योगम् अन्विष्य किमर्थम् उद्योगमन्विष्य जीवनयापनार्थं कञ्चित् उद्योगमन्विष्य यथा कथञ्चित् कार्यव्यापृता सञ्जाता अर्थः स्पष्ट अस्ति कार्यव्यापृता नाम कार्ये लेगे पुनलो कार्यलग्न बभूव अवगतम् सा स्वकीयस्य भाग्यस्य परिस्थितेश्च वैपरीत्यम् अवगत्य सर्वं सोढुं समुद्यता बभूव सा स्वकीयस्य भाग्यस्य कस्य भाग्यस्य स्वकीयस्य परिस्थितेः च वैपरीत्यम् अवगत्य किम् अवगत्य परिस्थितेः वैपरीत्यम् अवगत्य विपरीत भावम् अर्थात मम भाग्यं मम स्थितिः इदानीं विपरीत दिशि अस्ति अर्थात मम गमन यात्रा तथा सम्यक् नास्ति सरला नास्ति कठिना वर्तते मम भाग्यम् इदानीं विपरीतं गच्छति विपरीत्यम् अवगत्य सर्वं सोढुं समुद्यता बभूव कीदृशी बभूव सर्वं सोढुं समुद्यता बभूव সবকিছু করার জন্য সে নিজেকে তৈরি করে নিল অবগতম प्रायः सामान्य गृहात् समागता सा धनसम्पन्नी अस्मदीय गृहे समन्वयं स्थापयितुं विफला सञ्जाता तस्मादेव कारणात् सा सम्बन्धमिमं पुनः संयोजयितुं स्वकीयपक्षतः कमपि प्रयासं न सम्पादितवती प्रायः श्वशुरालये
प्राप्ताभिः विविधाभिः कटुकानुभूतिभिः सा ध्वस्तमानसा मर्मणि आहता च विद्यते इत्येवं चिन्तयन् एव उमेशः निद्रावशकः जातः। किं वदति प्रायः सामान्य गृहात् समागता सा कुतः समागता सामान्य गृहात् समागता सा सामान्य गृहात् समागता सा धनसम्पन्ने अस्मदीय गृहे अस्मदीयः गृहं कीदृशमस्ति धनसम्पन्नम् अस्ति अर्थात् पार्वत्याः गृहस्थाः दरिद्राः आसन् उमेशस्य गृहस्थाः धनिकाः सन्ति अतः धनसम्पदवान् अस्ति कः उमेशः सा धनसम्पद्विहीना हीना वा अस्ति का पार्वती अतः अस्मदीय गृहे समन्वयं स्थापयितुं विफला संजाता यस्य गृहे यावन् भवति तस्य आकाङ्क्षा अपि तावन् भवति न वा इतोपि यस्य गृहे यावन् भवति तस्य तावान् अपेक्षा भवति तद् अधिकम् अपेक्षा भवति न वा इतोपि इति चिन्ता भवति परन्तु सा तु विफला आसीत् यतोहि तस्याः गृहे धनं तथा नास्ति सा कुतः आगतवती दरिद्रगृहात् आगतवती अस्ति सामान्यगृहात् आगतवती अस्ति तस्याः पार्श्वे तथा धनं नासीत् परन्तु धनसम्पन्ने उमेशगृहे आगत्य सा समन्वयं स्थापयितुं विफला सञ्जाता तस्मादेव कारणात् सा सम्बन्धं पुनः संयोजयितुं स्वकीयपक्षतः प्रयासं न सम्पादितवती प्रयासं न सम्पादितवती चिन्तयतु भवत्याः गृहे बहु धनमस्ति धनिकः अस्ति अतः अहं तत्र गतवान् अस्मि कश्चित् मां किम् उक्तवान् मां तत्र निष्कासितवान् किम् अहं तत्र पुनः गन्तुम् इच्छामि वा नेच्छामि खलु सा तत्र आगतवती अस्ति परन्तु एते तां निवारितवती एते तान् निवारितवन्तः इति कारणात् सा इदानीं पुनः तत्र गन्तुम् अथवा सम्बन्धस्य संयोजनं कर्तुं प्रयत्नमेव न कृतवती अर्थः स्पष्टः अस्ति प्रायः श्वशुरालये प्राप्ताभिः विविधाभिः कटुकानुभूतिभिः सा ध्वस्तमानसा मर्मणि आहता च विद्यते प्रायः श्वशुरालये कुत्र श्वशुरालये प्राप्ताभिः विविधाभिः कटुकानुभूतिभिः सा ध्वस्तमानसा का ध्वस्तमानसा पार्वती ध्वस्तमानसा मर्मणि आहता च मर्मणि नाम মনে মনে আহত হলো মনে মনে আহত হওয়া বলে কুরে কুরে খাওয়া বলে না আচ্ছা ওই মর্মে মর্মে আহত হওয়া মর্মে মর্মে আহত হওয়া কোনো কষ্টে কি হয় কেউ তোমায় কষ্ট দিচ্ছে তুমি সেটা কারোর কাছে তুমি স্পষ্ট করে বলতেও পারছো না অথচ নিজের মনের মধ্যে রেখে সেটা তোমাকে যেন শেষ করে দিচ্ছে
কেন, আর সেই কষ্টটা হচ্ছে সব থেকে বাজে কষ্ট। এটার ফলে আমাদের শরীরের উপরে অনেক প্রভাব পড়ে। ঠিক আছে, সাধ্বস্ত মানসা মর্মণি চ आहता विद्यते इत्येवं चिन्तयन् एव उमेशः निद्रावशतः जातः। अर्थात् उमेशः निद्रायां गतः, उमेशः निद्रायां गतवान्। अर्थः स्पष्टः अस्ति? आम् आम् महोदय। ध्वस्त मनसा मर्मणि आहता किमर्थं भवति? सा सा अर्थ अर्थः अर्थः का? सा ধ্বস্ত মানসা অর্থাৎ মনের দিক থেকে ভেঙে পড়া, এবং এই যে মর্মণি আহত, মানে মর্মে মর্মে আহত হওয়া, মর্মে মর্মে আহত হওয়া, মর্মণি চ आहता विद्यते इत्येवं चिन्तयन् एव उमेशः निद्रावशतः जातः, उमेशः निद्रायां गतः। अर्थः स्पष्टः अस्ति? आम् द्रवशगः द्रवशग अवशगः अवशगः शब्दस्य किमर्थः? निद्रा निद्रा वशगः, वश गच्छति इति वशगः, के गच्छति इति खगः वदामः खलु। ख नाम किम्? आकाशः। आकाश। आकाशे गच्छति इति खगः खलु, तथैव वशं गच्छति इति वशगः, निद्रायां वशगः निद्रावशगः। अर्थात निद्रायाम् आविष्टः अस्ति इत्यर्थः। खं गच्छति इति खगः, वशं गच्छति इति वशः। किं करोति परस्मिन् दिवसे वयं पश्यामः। अधुना किमस्ति, भवतीनां परीक्षा अस्ति खलु, परीक्षा कदा भविष्यति? आम् महोदय। ग्रुप् मध्ये उक्तं खलु, सेप्टेम्बर् मासस्य दिनाङ्कः तत्रैव महाराजेन उक्तः अस्ति खलु। पृष्ठा वदामि। न श्रूयते महोदय।
हरि ओम, श्रूयते खलु? श्रूयते तर्हि अस्माकं परीक्षा प्रायः सेप्टेम्बर् मासे एव भविष्यति। दिनाङ्कम् अहं सूचयामि अथवा प्रतिष्ठानपक्षतः सूच्यते। परीक्षायां प्रायः सर्वेषां पत्रं भिन्नं भिन्नं भविष्यति। आं पृथक् महोदय। पृथक् पत्राणि भविष्यन्ति, अतः सम्यक् पठन्तु। यत् पाठितं तदेव भविष्यति परीक्षायां, सम्यक् लिखन्तु, चिन्ता नास्ति। यतः इतः परं अहं प्रायः 24 मम जायिनिङ्ग् अस्ति, अतः अहं गमिष्यामि। पुनः 23 पश्यामि, 23 कश्चित् वर्गं वासुदेवः प्रायः भवतीनां वर्गं स्वीकरिष्यति। अहं गुरुवासरे प्रायः वर्गं स्वीकरिष्यामि। पुनः गुरुवासरे अहं वर्गं स्वीकरिष्यामि अथवा शनिवासरे अहं सूचयामि। अतः भवत्यः ध्यानेन पठन्तु। कुत्रापि क्लेशः अस्ति चेत्, सन्देहः अस्ति चेत् मां पृच्छतु, परन्तु परीक्षायां सम्यक् लिखतु। अद्य मम गृहे एका पूजा अस्ति, अतः अहम् अद्य अत्रैव विरमामि। आम्, आं महोदय। अस्तु, सर्वेभ्यः नमो नमः। পরে বৃহস্পতিবার বা শনিবার, তাই তো আপনারটা? হ্যাঁ, আমি পরে, এরপরে বৃহস্পতিবার শনিবার আমি ক্লাসটা নেব। মানে পরের শনিবার আমি বলে তো? দেবো। এই শনিবার তো না? হ্যাঁ, এই শনিবার নয়। ঠিক আছে। আচ্ছা, ঠিক আছে।